ॐ श्री गुरुभ्यो नमः हरिः ॐ ॐ अपैतो मृत्युरमृतं न आगन् वैवस्वतो नो अभयं कृणोतु पर्णं वनस्पतेरिवाभिन्नश्रीयतागं रजःसचतान्नश्चेपतिः परं मृत्यो अनुपरे हि पन्थाय यस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्वते ते ब्रवीमि मानः प्रजागं रीरिषो मोत वीरान् वातं प्राणं मनसान्वारभामहे प्रजापतिं यो भुवनस्य गोपाः स नो मृत्योऽस्त्रायथान् पात्वगं हसोज्योग्जीवा जरामशीमहि अमुत्र भूया दधयद्यमस्य बृहस्पते अभिशस्तेरमुञ्चः प्रत्यौहतामश्विना मृत्युमस्माद्देवानामग्ने भिषजा शचीभिः हरिगुं हरन्तमनुयन्ति देवा विश्वस्येशानं वृषभं मतीनां ब्रह्मस्वरूपमनुमेदमगाद्दयनं मा विबधेर्विक्रमस्व शल्कैरग्निमिन्धान उभो लोकौ सनेमहम् उभयोर्लोकयोर्रुद्ध्वाति मृत्युं तराम्यहम् मा छेदो मृत्यो मा वधेर्मा मे बलं विव्रहो मा प्रमोषीः प्रजां मा मेरीरिष आयुरुग्रहृचक्षसं त्वा हविषा विधेम मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानो वधेः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधेर्हविष्मन्तो नमसा विधेम ते प्रजापते न त्वदेतान्यन्यो विश्वाजातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयज्ञस्यामपतयोरगीणाम् यत इन्द्रभयामहे ततो नो अभयं गृधे मघवं छग्भितवतन्न ओतये विद्वेषो विमृधो जहि स्वस्तिदा विशस्पतिर्वृत्रः विमृधो वशी वृषेन्द्रः पुर एतो नः स्वस्तिदा अभयं करः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ शान्तिः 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 हरिः ॐ